बहु सन्तोषः अस्मि। नमस्कारः, धन्यवादाः महोदय। अद्य किम्? अद्य विशेषं भवान् जानाति वा एतत् किम्? एतद् स्यूतं। बहुवर्णकृतं स्यूतम्। एतत् स्यूतं राजस्थानस्य अस्ति। राजस्थाने जयपुर मध्ये स्वीकृतवान्। एतत् किं जानाति वा? लेखनी। एतद् लेखन्याः वयं लिखामः। श्यामवर्णलेखनी। सत्यं। कृष्णवर्ण इति अपि वक्तुं शक्यते। एतत् किं जानाति वा? कैप इति आङ्ग्लभाषे। आम्, सत्यम्। आङ्ग्लभाषे क्याप् इति वदामः, परन्तु संस्कृते लेखन्याः शिरस्त्राणम् इति वदामः। बहु सम्यक्। शिरस्त्राणम् इत्युक्ते टोपी, क्याप्।